गणेशपुराणं क्रीडाखण्ड सप्तदशोऽध्यायः। काशीराज्ञे भृशुण्डोराश्रमे गमनम्। क उवाच आगतं राजशार्दूलं मुने पप्रच्छ सादरम्। मेघगम्भीरया वाचा सर्वज्ञोऽपि विनायकः। त्वया किमुक्तं तत्राथ तेन वा भाषितं नु किम्? वद मे नृप तत्सर्वं श्रुत्वा वक्ष्यामि ते मतिम्। नृप उवाच तस्मै ते कथितं वाक्यं मयापि प्रार्थितं बहु। स उवाच मुनिकस्त्वं कोऽसावपि विनायकः। उपास्य रूपं बिभ्रूयात् तदा यास्येतमीक्षितुम्। एवं निराकृतस्तेन मार्गचिन्तापरं समाम्। प्रेषयामास स्वगृहं दत्त्वा मूर्ध्निकरं मम। निमीलितधृशं चक्रे क्षुणादुन्मील्य लोचने। तावददर्श पुरतः स्थितं त्वां स्वगृहे सुर। स्मृत्वा श्रमपदं तस्य हर्षश्चेतसि जायते। अहसीदिति श्रुत्वैव वाक्यं तस्य विनायकः। विनायक उवाच श्रान्तोऽसि नृप शार्दूल पुनर्गच्छ तमाश्रमम्। गजाननेति मन्नाम श्रुत्वा यास्यत्यसौ मुनिः। एवं वदति तस्मिंस्तु सर्वरूपे विनायके। तावददर्श भृशुण्डेरात्मानमाश्रमे स्थितम्। पुनर्दृष्ट्वा स नृपतिं हृदि तर्कनथाकरोत्। किमर्थं पुनरायातो राजा किं वा वदिष्यति? तत ऊचे नमस्कृत्य राजा तं मुनिपुङ्गवम्। आकारयति त्वां विप्र स्वामी तव गजाननः। नाममात्रे श्रुते तस्य जगर्ष च मुमूर्छ च। रोमाञ्चित शरीरोऽसौ आनन्दाश्रु मुमुचः। यदि पक्षो भवेतां मे तदोड्डीय गतो भवम्। इत्युत्कण्ठतया विप्रः प्रतस्ते भूभुजा सह। भृशुण्डो चलिते पृथ्वी कदाप्यचलिते मुनो। चचाल सम्मुखी भूत्वा कम्पन्ति तमथ ब्रवीत्। रक्ष मां मुनिशार्दूल न भीर्मत्तो धरे तव। गजाननं निजं नाथं द्रष्टुं यामि त्वरान्वितः। इत्युक्त्वा तां पुरो यातुं चलितो स द्विजोत्तमः। पदे दत्ते तृतीये तु दर्शयामास तां पुरीं। दृष्ट्वा पुरीं नृपो हर्षात् उवाच मुनिपुङ्गवम्। त्वत्प्रसादात् इदं प्राप्तं पत्तनं वेगवत्तया। तपतां चपतां दुर्ज्ञो महिमा भवतां मुनि। इत्युक्त्वा शीघ्रमनयत् स्वगृहं तं नृपोत्तमः। उपवेश्य भृशुण्डिं तम् आसने काञ्चनोत्तरे।
उपवेश्य ब्रूषुण्डिं तम् आसने काञ्चनोत्तरे अपूजयन् महाभक्त्या पाद्यार्घं विष्टरादिभिः ऋषिरुवाच प्रतारितोऽहं नृपते नेक्षेत्तावद्गजाननं तं प्रदर्शय नो चेत् त्वां शप्त्वा यास्ये निजाश्रमं नृपोवाच क्रीडते बालभावेन बालमध्ये गजाननः वीरो यथा धूलिलिप्तस्तथैवायं विराजते ददर्श च मुनिस्तं तु शुण्डादण्डविराजितं कोटिसूर्यप्रतीकाशं द्विभुजं द्विरदाननम् उवाच नृपतिं क्रोधात् कथमेनं नमाम्यहम् धिक्तं महान्तं यो राजन् नमस्ते सौलघीयसे तृणमत्ति कथं सिंहो गजगण्डविधारणः कवच श्रुतं तेन मुनेर्वाक्यं तमुवाच ततोर्भकः कौतुकाविष्टचित्तोऽसौ लीलाविग्रहवान् विभुः विनायकोवाच कीदृक्ते स भवेत् स्वामी ब्रूषुण्डे वद साम्प्रतम् मुनिरुवाच दिव्याम्बरो दशभुजो मुक्तामाला विभूषितः सिद्धिबुद्धियुतः कर्णकुण्डलाभ्यां विराजितः शुण्डादण्डमुकोलम्बकर्णसिन्दूरमण्डितः अहिशोभिमहानाभिः क्वणच्छरणनूपुरः महामुकुट्टशोभाढ्यो दशायुधलसत्करः एकदन्तभालचन्द्रः क्षुद्रघण्टाविराजितः मयूरवाहनो देववृन्दवन्दितपादुकः कवच इति तद्वचनं श्रुत्वा पद्मासनगतः स्वयं तादृग्रूपो भवद्बालः सृष्टिरक्षापहारकृत् ब्रूषुण्डितं निरीक्ष्यैव स्वयोपास्यं गजाननं लुलुण्ठ भूमौ प्रेम्णा स प्रतिपत्ति पराङ्मुखः ननर्त परमानन्दो रोमाञ्चितशरीरवान् देहभावं प्रपद्यात् प्रणनाम यथाविधि पूजयामास विधिवत् उपचारै पृथक् पृथक् ओचे राजा महापुण्यं फलितं पूर्वजन्मजं देवभक्तभवं सौख्यं दृष्टमद्य मयाद्भुतम् उभाभ्यां प्रणिपत्यथ पुपूज च यथाविधि मगासनगतौ तौ तु परस्परमथोचतुः आलिङ्ग्य दशदोर्दण्डैः परमात्मा जहर्ष च सगद्गदौ निरीक्ष्यैतौ साश्रु राजा ततोऽध्यभूत् गजानन उवाच तव निष्ठा मया ज्ञायी राज्ञा चापि निवेदिता अत एष धृतो वेषो दशदोर्दण्डमण्डितः यथा यथा जनोऽन्योऽपि ध्यात्वा मां भजते मुनिं तथा तथाहं रूपाणि करोमि च ददामि च वाञ्छितं तस्य लोकस्य विश्वासेन भजत्यसा दुष्टभारभयाक्रान्ता धरित्री सत्यलोकगा ब्रह्माणं शरणं याता तेनाहं प्रतिबोधितः
आदित्याश्च वरेणाहं जातकश्यपनन्दनः भुव भारं हरिष्यामि शक्रादींश्च निजे पदे स्थापयिष्यामि दैत्यानां नाशं कृत्वाप्यनेकधा तवोत्कटमनुष्ठानं दृष्ट्वाहमीदृशो भवम् देवान्तकं सह भ्रात्रा हत्वा यामि निजं पदम् ऋषिरुवाच दृष्ट्वा तवाङ्घ्रियुगलं सर्वलोकसुखावहम् सर्वक्लेशहरं देव वन्द्यं काङ्क्षितदं प्रभो कृतकृत्य पवित्रश्च जाताहं तव दर्शनात् वरं मे देहि विश्वात्मन् तेन तृप्तो भवाम्यहम् यदा यदाहं ध्यायामि रूपेणानेन विघ्नप तदा तदा मे प्रत्यक्षो भवेत् करुणानिधे आशापूरक इत्येवं नामते ख्यातिमेतु च गजानन उवाच यदा यदा वाञ्छसे त्वं तदा यास्यामि तेऽन्तिकम् भक्तिभावादिदं नाम त्वयोक्तं ख्यातिमेष्यति क उवाच एवं वरौ समाकर्ण्य प्रणनाम मुदा मुनिः प्रणते तु मुनौ तस्मिन् पुनः प्रोचे गजाननः निधाय मस्तके हस्तं शनैस्तस्य द्विजस्य सह यद्यत्ते वाञ्छितं ब्रह्मन् तत्सर्वं सिद्धिमेष्यति अविस्मृतिश्च भविता मम नित्यं मुने तव क उवाच एवमुक्ता बालरूपश्चिक्रीडस विनायकः सोऽपि पद्मासनगतो ध्यानमेवान्वपद्यत आश्चर्यं परामं चक्रुः सर्वलोकास्तदाद्भुतम् निरीक्ष्य बालरूपस्य चरितं परमात्मनः काशीराजो वदत्तत्र धन्योऽहं जगतीतले दर्शनं प्राप्तवानस्य ब्रह्मादीनां सुदुर्लभम् तं च बालं करे धृत्वा निनायान्तर्गृहं मुदा भोजयामास स्वाद्वन्नं शाययामास पूर्ववत् आज्ञां गृहीत्वा सुष्वाप स्वयं च पूर्ववन्मुने आज्ञां गृहीत्वा सुष्वाप स्वयं च पूर्ववन्मुने इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 17 अध्यायः।